अथ श्रीताराशतनाम स्तोत्रम्। श्रीशिव उवाच। ॐ तारिणी तरला तन्वे तारा तरुणवल्लरी तीव्ररूपा तरी श्यामा तनुषेण पयोधरा तुरीया तरुणा तीव्रा गमना नीलवाहिनी उग्रतारा जया चण्डी श्रीमदेकजटाशिरा तरुणी शाम्भवी छिन्ना भाला च भद्रतारिणी उग्रा चोग्रप्रभा नीला कृष्णा नीलसरस्वती द्वितीया शोभना नित्या नवीना नित्यनूतना चण्डिका विजयाराध्या देवी गगनवाहिनी अट्टहास्या करालास्या चरास्यादितिपूजिता सगुणा सगुणाराध्या हरीन्द्रदेवपूजिता रक्तप्रिया च रक्ताक्षी रुधिरास्य विभूषिता बलिप्रिया बलिरता दुर्गा बलवती बला बलप्रिया बलरता बलरामप्रपूजिता अर्धकेशेश्वरी केशा केशवासविभूषिता पद्ममाला च पद्माक्षी कामाख्या गिरिनन्दिनी दक्षिणा चैव दक्षा च दक्षजा दक्षिणे रता वज्रपुष्पप्रिया रक्ता प्रिया कुसुमभूषिता माहेश्वरी महादेवा प्रिया पञ्चविभूषिता इडा च पिङ्गला चैव सुषुम्ना प्राणरूपिणी गान्धारी पञ्चमी पञ्चा ननादिपरिपूजिता तथ्यविद्या तथ्यरूपा तथ्यमार्गानुसारिणी तत्त्वप्रिया तत्त्वरूपा तत्त्वज्ञानात्मिका नघा ताण्डवाचारसन्तुष्टा ताण्डवप्रियकारिणी तालदानरता क्रूरा तापिनी तरणी प्रभा त्रपायुक्ता त्रपामुक्ता तर्पिता तृप्तिकारिणी तारुण्यभावसन्तुष्टा शक्तिर्भक्तानुरागिणी शिवासक्ता शिवरतिः शिवभक्तिपरायणा ताम्रद्युतिस्ताम्ररागा ताम्रपात्रप्रभोजिनी बलभद्रप्रेमरता बलिभुग्बलिकल्पिनी रामरूपा रामशक्ति रामरूपानुकारिणी इत्येतत्कथितं देवी रहस्यं परमाद्भुतं श्रुत्वा मोक्षमवाप्नोति तारादेव्याः प्रसादतः। य इदं पठति स्तोत्रं तारास्तुतिरहस्यकं सर्वसिद्धियुतो भूत्वा विहरिष्यति मण्डले तस्यैव मन्त्रसिद्धिः स्यान् मम सिद्धिरनुत्तमा भवत्येव महामाये सत्यं सत्यं न संशयः। मन्दे मङ्गलवारे च यः पठेन्निशि संयतः तस्यैव मन्त्रसिद्धिः स्यात् गाणपत्यं लभेत् सः। श्रद्धया श्रद्धया वापि पठेत् तारारहस्यकं सोचिरेणैव कालेन जीवन्मुक्तः शिवो भवेत्। सहस्रावर्तनात् देवे पुरश्चर्या फलं लभेत्। एवं सततयुक्ता ये ध्यायन्तस्त्वामुपासते ते कृतार्था महेशानि मृत्युसंसारवर्त्मनः। श्रीशिव उवाच। ॐ तारिणी तरला तन्वे तारा तरुणवल्लरी तीव्ररूपा तरी श्यामा तनुषेण पयोधरा तुरीया तरुणा तीव्रा गमना नीलवाहिनी उग्रतारा जया चण्डी श्रीमदेकजटाशिरा तरुणी शाम्भवी छिन्ना भाला च भद्रतारिणी उग्रा चोग्रप्रभा नीला कृष्णा नीलसरस्वती द्वितीया शोभना नित्या। नवीना नित्यनूतना। चण्डिका विजयाराध्या देवी गगनवाहिनी। अट्टहास्या करालास्या चरास्यादितिपूजिता। सगुणा सगुणाराध्या हरीन्द्रदेवपूजिता। रक्तप्रिया च रक्ताक्षी रुधिरास्य विभूषिता। बलिप्रिया बलिरता दुर्गा बलवती बला। बलप्रिया बलरता बलरामप्रपूजिता। अर्धकेशेश्वरी केशा केशवासविभूषिता। पद्ममाला च पद्माक्षी कामाख्या गिरिनन्दिनी। दक्षिणा चैव दक्षा च दक्षजा दक्षिणे रता। वज्रपुष्पप्रिया रक्ता प्रिया कुसुमभूषिता। माहेश्वरी महादेवा प्रिया पञ्चविभूषिता। इडा च पिङ्गला चैव सुषुम्ना प्राणरूपिणी। गान्धारी पञ्चमी पञ्चा ननादिपरिपूजिता। तथ्यविद्या तथ्यरूपा तथ्यमार्गानुसारिणी। तत्त्वप्रिया तत्त्वरूपा तत्त्वज्ञानात्मिका नघा। ताण्डवाचारसन्तुष्टा ताण्डवप्रियकारिणी। तालदानरता क्रूरा तापिनी तरणी प्रभा। त्रपायुक्ता त्रपामुक्ता तर्पिता तृप्तिकारिणी। तारुण्यभावसन्तुष्टा शक्तिर्भक्तानुरागिणी। शिवासक्ता शिवरतिः शिवभक्तिपरायणा। ताम्रद्युतिस्ताम्ररागा ताम्रपात्रप्रभोजिनी। बलभद्रप्रेमरता बलिभुग्बलिकल्पिनी। रामरूपा रामशक्ति रामरूपानुकारिणी। इत्येतत्कथितं देवी रहस्यं परमाद्भुतं। श्रुत्वा मोक्षमवाप्नोति तारादेव्याः प्रसादतः। य इदं पठति स्तोत्रं तारास्तुतिरहस्यकं। सर्वसिद्धियुतो भूत्वा विहरिष्यति मण्डले। तस्यैव मन्त्रसिद्धिः स्यान् मम सिद्धिरनुत्तमा। भवत्येव महामाये सत्यं सत्यं न संशयः। मन्दे मङ्गलवारे च यः पठेन्निशि संयतः। तस्यैव मन्त्रसिद्धिः स्यात् गाणपत्यं लभेत् सः। श्रद्धया श्रद्धया वापि पठेत् तारारहस्यकं। सोचिरेणैव कालेन जीवन्मुक्तः शिवो भवेत्। सहस्रावर्तनात् देवे पुरश्चर्या फलं लभेत्। एवं सततयुक्ता ये ध्यायन्तस्त्वामुपासते। ते कृतार्था महेशानि मृत्युसंसारवर्त्मनः। श्रीशिव उवाच। ॐ तारिणी तरला तन्वे तारा तरुणवल्लरी। तीव्ररूपा तरी श्यामा तनुषेण पयोधरा। तुरीया तरुणा तीव्रा गमना नीलवाहिनी। उग्रतारा जया चण्डी श्रीमदेकजटाशिरा। तरुणी शाम्भवी छिन्ना भाला च भद्रतारिणी। उग्रा चोग्रप्रभा नीला कृष्णा नीलसरस्वती। द्वितीया शोभना नित्या नवीना नित्यनूतना। चण्डिका विजयाराध्या देवी गगनवाहिनी। अट्टहास्या करालास्या चरास्यादितिपूजिता। सगुणा सगुणाराध्या हरीन्द्रदेवपूजिता। रक्तप्रिया च रक्ताक्षी रुधिरास्य विभूषिता। बलिप्रिया बलिरता दुर्गा बलवती बला। बलप्रिया बलरता बलरामप्रपूजिता। अर्धकेशेश्वरी केशा केशवासविभूषिता। पद्ममाला च पद्माक्षी। कामाख्या गिरिनन्दिनी। दक्षिणा चैव दक्षा च दक्षजा दक्षिणे रता। वज्रपुष्पप्रिया रक्ता प्रिया कुसुमभूषिता। माहेश्वरी महादेव प्रिया पञ्चविभूषिता। इडा च पिङ्गला चैव सुषुम्ना प्राणरूपिणी। गान्धारी पञ्चमी पञ्चा ननादिपरिपूजिता। तथ्यविद्या तथ्यरूपा तथ्यमार्गानुसारिणी। तत्त्वप्रिया तत्त्वरूपा तत्त्वज्ञानात्मिका नघा। ताण्डवाचारसन्तुष्टा ताण्डवप्रियकारिणी। तालदानरता क्रूरा तापिनी तरणी प्रभा। त्रपायुक्ता त्रपामुक्ता तर्पिता तृप्तिकारिणी। तारुण्यभावसन्तुष्टा शक्तिर्भक्तानुरागिणी। शिवासक्ता शिवरतिः शिवभक्तिपरायणा। ताम्रद्युतिस्ताम्ररागा ताम्रपात्रप्रभोजिनी। बलभद्रप्रेमरता बलिभुग्बलिकल्पिनी। रामरूपा रामशक्ति रामरूपानुकारिणी। इत्येतत्कथितं देवी रहस्यं परमाद्भुतं। श्रुत्वा मोक्षमवाप्नोति तारादेव्याः प्रसादतः। य इदं पठति स्तोत्रं तारास्तुतिरहस्यकं। सर्वसिद्धियुतो भूत्वा विहरिष्यति मण्डले। तस्यैव मन्त्रसिद्धिः स्यान् मम सिद्धिरनुत्तमा। भवत्येव महामाये सत्यं सत्यं न संशयः। मन्दे मङ्गलवारे च यः पठेन्निशि संयतः। तस्यैव मन्त्रसिद्धिः स्यात् गाणपत्यं लभेत् सः। श्रद्धया श्रद्धया वापि पठेत् तारारहस्यकं। सोचिरेणैव कालेन जीवन्मुक्तः शिवो भवेत्। सहस्रावर्तनाद्देवे पुरश्चर्या फलं लभेत्। एवं सततयुक्ता ये ध्यायन्तस्त्वामुपासते। ते कृतार्था महेशानि मृत्युसंसारवर्त्मनः। श्रीशिव उवाच। ॐ तारिणी तरला तन्वे तारा तरुणवल्लरी। तीव्ररूपा तरी श्यामा तनुषेण पयोधरा। तुरीया तरुणा तीव्रा गमना नीलवाहिनी। उग्रतारा जया चण्डी श्रीमदेकजटाशिरा। तरुणी शाम्भवी छिन्ना भाला च भद्रतारिणी। उग्रा चोग्रप्रभा नीला कृष्णा नीलसरस्वती। द्वितीया शोभना नित्या नवीना नित्यनूतना। चण्डिका विजयाराध्या देवी गगनवाहिनी। अट्टहास्या करालास्या चरास्यादितिपूजिता। सगुणा सगुणाराध्या हरीन्द्रदेवपूजिता। रक्तप्रिया च रक्ताक्षी रुधिरास्य विभूषिता। बलिप्रिया बलिरता दुर्गा बलवती बला। बलप्रिया बलरता बलरामप्रपूजिता। अर्धकेशेश्वरी केशा केशवासविभूषिता। पद्ममाला च पद्माक्षी कामाख्या गिरिनन्दिनी। दक्षिणा चैव दक्षा च दक्षजा दक्षिणे रता। वज्रपुष्पप्रिया रक्ता प्रिया कुसुमभूषिता। माहेश्वरी महादेव प्रिया पञ्चविभूषिता। इडा च पिङ्गला चैव सुषुम्ना प्राणरूपिणी। गान्धारी पञ्चमी पञ्चा ननादिपरिपूजिता। तथ्यविद्या तथ्यरूपा तथ्यमार्गानुसारिणी। तत्त्वप्रिया तत्त्वरूपा तत्त्वज्ञानात्मिका नघा। ताण्डवाचारसन्तुष्टा ताण्डवप्रियकारिणी। तालदानरता क्रूरा तापिनी तरणिप्रभा त्रपायुक्ता त्रपामुक्ता तर्पिता तृप्तिकारिणी। तारुण्यभावसन्तुष्टा शक्तिर्भक्तानुरागिणी शिवासक्ता शिवरतिः शिवभक्तिपरायणा। ताम्रद्युतिस्ताम्ररागा ताम्रपात्रप्रभोजिनी बलभद्रप्रेमरता बलिभुग्बलिकल्पिनी। रामरूपा रामशक्ति रामरूपानुकारिणी। इत्येतत्कथितं देवी रहस्यं परमाद्भुतं श्रुत्वा मोक्षमवाप्नोति तारादेव्याः प्रसादतः। य इदं पठति स्तोत्रं तारास्तुतिरहस्यकं सर्वसिद्धियुतो भूत्वा विहरिष्यति मण्डले। तस्यैव मन्त्रसिद्धिः स्यान् मम सिद्धिरनुत्तमा भवत्येव महामाये सत्यं सत्यं न संशयः। मन्दे मङ्गलवारे च यः पठेन्निशि संयतः तस्यैव मन्त्रसिद्धिः स्यात् गाणपत्यं लभेत् सः। श्रद्धया श्रद्धया वापि पठेत् तारारहस्यकं सोचिरेणैव कालेन जीवन्मुक्तः शिवो भवेत्। सहस्रावर्तनाद्देवे पुरश्चर्याफलं लभेत्। एवं सततयुक्ता ये ध्यायन्तस्त्वामुपासते ते कृतार्था महेशानि मृत्युसंसारवर्त्मनः। श्रीशिव उवाच। ॐ तारिणी तरला तन्वे तारा तरुणवल्लरी तीव्ररूपा तरी श्यामा तनुषेण पयोधरा तुरीया तरुणा तीव्रा गमना नीलवाहिनी उग्रतारा जया चण्डी श्रीमदेकजटाशिरा तरुणी शाम्भवी छिन्ना भाला च भद्रतारिणी उग्रा चोग्रप्रभा नीला कृष्णा नीलसरस्वती द्वितीया शोभना नित्या नवीना नित्यनूतना चण्डिका विजयाराध्या देवी गगनवाहिनी अट्टहास्या करालास्या चरास्यादितिपूजिता सगुणा सगुणाराध्या हरीन्द्रदेवपूजिता रक्तप्रिया च रक्ताक्षी रुधिरास्य विभूषिता बलिप्रिया बलिरता दुर्गा बलवती बला बलप्रिया बलरता बलराम प्रपूजिता अर्धकेशेश्वरी केशा केशवासविभूषिता पद्ममाला च पद्माक्षी कामाख्या गिरिनन्दिनी दक्षिणा चैव दक्षा च दक्षजा दक्षिणे रता वज्रपुष्पप्रिया रक्ता प्रिया कुसुमभूषिता माहेश्वरी महादेवा प्रिया पञ्चविभूषिता इडा च पिङ्गला चैव सुषुम्ना प्राणरूपिणी गान्धारी पञ्चमी पञ्चा ननादिपरिपूजिता तथ्यविद्या तथ्यरूपा तथ्यमार्गानुसारिणी तत्त्वप्रिया तत्त्वरूपा तत्त्वज्ञानात्मिका नघा ताण्डवाचारसन्तुष्टा ताण्डवप्रियकारिणी तालदानरता क्रूरा तापिनी तरणिप्रभा त्रपायुक्ता त्रपामुक्ता तर्पिता तृप्तिकारिणी तारुण्यभावसन्तुष्टा शक्तिर्भक्तानुरागिणी शिवासक्ता शिवरतिः शिवभक्तिपरायणा ताम्रद्युतिस्ताम्ररागा ताम्रपात्रप्रभोजिनी बलभद्रप्रेमरता बलिभुग्बलिकल्पिनी रामरूपा रामशक्ति रामरूपानुकारिणी। इत्येतत्कथितं देवी। रहस्यं परमाद्भुतं श्रुत्वा मोक्षमवाप्नोति तारादेव्याः प्रसादतः। य इदं पठति स्तोत्रं तारास्तुतिरहस्यकं सर्वसिद्धियुतो भूत्वा विहरिष्यति मण्डले। तस्यैव मन्त्रसिद्धिः स्यान् मम सिद्धिरनुत्तमा भवत्येव महामाये सत्यं सत्यं न संशयः। मन्दे मङ्गलवारे च यः पठेन्निशि संयतः तस्यैव मन्त्रसिद्धिः स्यात् गाणपत्यं लभेत् सः। श्रद्धया वापि पठेत्तारारहस्यकं सोचिरेणैव कालेन जीवन्मुक्तः शिवो भवेत्। सहस्रावर्तनाद्देवे पुरश्चर्या फलं लभेत्। एवं सततयुक्ता ये ध्यायन्तस्त्वामुपासते ते कृतार्था महेशानि मृत्युसंसारवर्त्मनः। श्रीशिव उवाच। ॐ तारिणी तरला तन्वे तारा तरुणवल्लरी तीव्ररूपा तरी श्यामा तनुषेण पयोधरा तुरीया तरुणा तीव्रा गमना नीलवाहिनी उग्रतारा जया चण्डी श्रीमदेकजटाशिरा तरुणी शाम्भवी छिन्ना भाला च भद्रतारिणी उग्रा चोग्रप्रभा नीला कृष्णा नीलसरस्वती द्वितीया शोभना नित्या नवीना नित्यनूतना चण्डिका विजयाराध्या देवी गगनवाहिनी अट्टहास्या करालास्या चरास्यादितिपूजिता सगुणा सगुणाराध्या हरीन्द्रदेवपूजिता रक्तप्रिया च रक्ताक्षी रुधिरास्य विभूषिता बलिप्रिया बलिरता दुर्गा बलवती बला बलप्रिया बलरता बलराम प्रपूजिता अर्धकेशेश्वरी केशा केशवासविभूषिता पद्ममाला च पद्माक्षी कामाख्या गिरिनन्दिनी दक्षिणा चैव दक्षा च दक्षजा दक्षिणे रता वज्रपुष्पप्रिया रक्ता प्रिया कुसुमभूषिता माहेश्वरी महादेवा प्रिया पञ्चविभूषिता इडा च पिङ्गला चैव सुषुम्ना प्राणरूपिणी गान्धारी पञ्चमी पञ्चा ननादिपरिपूजिता तथ्यविद्या तथ्यरूपा तथ्यमार्गानुसारिणी तत्त्वप्रिया तत्त्वरूपा तत्त्वज्ञानात्मिका नघा ताण्डवाचारसन्तुष्टा ताण्डवप्रियकारिणी तालदानरता क्रूरा तापिनी तरणी प्रभा त्रपायुक्ता त्रपामुक्ता तर्पिता तृप्तिकारिणी तारुण्यभावसन्तुष्टा शक्तिर्भक्तानुरागिणी शिवासक्ता शिवरतिः शिवभक्तिपरायणा ताम्रद्युतिस्ताम्ररागा ताम्रपात्रप्रभोजिनी बलभद्रप्रेमरता बलिभुग्बलिकल्पिनी रामरूपा रामशक्ति रामरूपानुकारिणी इत्येतत्कथितं देवी रहस्यं परमाद्भुतं श्रुत्वा मोक्षमवाप्नोति तारादेव्याः प्रसादतः। य इदं पठति स्तोत्रं तारास्तुतिरहस्यकं सर्वसिद्धियुतो भूत्वा विहरिष्यति मण्डले। तस्यैव मन्त्रसिद्धिः स्यान् मम सिद्धिरनुत्तमा भवत्येव महामाये सत्यं सत्यं न संशयः। मन्दे मङ्गलवारे च यः पठेन्निशि संयतः तस्यैव मन्त्रसिद्धिः स्यात् गाणपत्यं लभेत् सः। श्रद्धया वापि पठेत्तारारहस्यकं सोचिरेणैव कालेन जीवन्मुक्तः शिवो भवेत्। सहस्रावर्तनाद्देवे पुरश्चर्याफलं लभेत्। एवं सततयुक्ता ये ध्यायन्तस्त्वामुपासते ते कृतार्था महेशानि मृत्युसंसारवर्त्मनः। श्रीशिव उवाच। ॐ तारिणी तरला तन्वे तारा तरुणवल्लरे तीव्ररूपा श्यामा तनुषेण पयोधरा तुरीया तरुणा तीव्रा गमना नीलवाहिनी उग्रतारा जया चण्डी श्रीमदेकजटाशिरा तरुणी शाम्भवी छिन्ना भाला च भद्रतारिणी उग्रा चोग्रप्रभा नीला कृष्णा नीलसरस्वती द्वितीया शोभना नित्या नवीना नित्यनूतना चण्डिका विजयाराध्या देवी गगनवाहिनी अट्टहास्या करालास्या चरास्यादितिपूजिता सगुणा सगुणाराध्या हरीन्द्रदेवपूजिता रक्तप्रिया च रक्ताक्षी रुधिरास्य विभूषिता बलिप्रिया बलिरता दुर्गा बलवती बला बलप्रिया बलरता बलराम प्रपूजिता अर्धकेशेश्वरी केशा केशवासविभूषिता पद्ममाला च पद्माक्षी कामाख्या गिरिनन्दिनी दक्षिणा चैव दक्षा च दक्षजा दक्षिणे रता वज्रपुष्पप्रिया रक्ता प्रिया कुसुमभूषिता माहेश्वरी महादेवा प्रिया पञ्चविभूषिता इडा च पिङ्गला चैव सुषुम्ना प्राणरूपिणी गान्धारी पञ्चमी पञ्चा ननादिपरिपूजिता तथ्यविद्या तथ्यरूपा तथ्यमार्गानुसारिणी तत्त्वप्रिया तत्त्वरूपा तत्त्वज्ञानात्मिका नघा ताण्डवाचारसन्तुष्टा ताण्डवप्रियकारिणी तालदानरता क्रूरा तापिनी तरणी प्रभा त्रपायुक्ता त्रपामुक्ता तर्पिता तृप्तिकारिणी तारुण्यभावसन्तुष्टा शक्तिर्भक्तानुरागिणी शिवासक्ता शिवरतिः शिवभक्तिपरायणा ताम्रद्युतिस्ताम्ररागा ताम्रपात्रप्रभोजिनी बलभद्रप्रेमरता बलिभुग्बलिकल्पिनी रामरूपा रामशक्ति रामरूपानुकारिणी इत्येतत्कथितं देवी रहस्यं परमाद्भुतं श्रुत्वा मोक्षमवाप्नोति तारादेव्याः प्रसादतः। य इदं पठति स्तोत्रं तारास्तुतिरहस्यकं सर्वसिद्धियुतो भूत्वा विहरिष्यति मण्डले तस्यैव मन्त्रसिद्धिः स्यान् मम सिद्धिरनुत्तमा भवत्येव महामाये सत्यं सत्यं न संशयः। मन्दे मङ्गलवारे च यः पठेन्निशि संयतः तस्यैव मन्त्रसिद्धिः स्यात् गाणपत्यं लभेत् सः। श्रद्धया श्रद्धया वापि पठेत्तारारहस्यकं सोचिरेणैव कालेन जीवन्मुक्तः शिवो भवेत्। सहस्रावर्तनाद्देवे पुरश्चर्याफलं लभेत्। एवं सततयुक्ता ये ध्यायन्तस्त्वामुपासते ते कृतार्था महेशानि मृत्युसंसारवर्त्मनः। श्रीशिव उवाच। ॐ तारिणी तरला तन्वे तारा तरुणवल्लरे तीव्ररूपा तरे श्यामा तनुषेण पयोधरा तुरीया तरुणा तीव्रा गमना नीलवाहिनी उग्रतारा जया चण्डी श्रीमदेकजटाशिराः। तरुणी शाम्भवी छिन्ना भाला च भद्रतारिणी उग्रा चोग्रप्रभा नीला कृष्णा नीलसरस्वती। द्वितीया शोभना नित्या नवीना नित्यनूतना चण्डिका विजयाराध्या देवी गगनवाहिनी। अट्टहास्या करालास्या चरास्यादितिपूजिता सगुणा सगुणाराध्या हरीन्द्रदेवपूजिता। रक्तप्रिया च रक्ताक्षी रुधिरास्य विभूषिता बलिप्रिया बलिरता दुर्गा बलवती बला बलप्रिया बलरता बलरामप्रपूजिता। अर्धकेशेश्वरी केशा केशवासविभूषिता पद्ममाला च पद्माक्षी कामाख्या गिरिनन्दिनी। दक्षिणा चैव दक्षा च दक्षजा दक्षिणे रता वज्रपुष्पप्रिया रक्ता प्रिया कुसुमभूषिता। माहेश्वरी महादेव प्रिया पञ्चविभूषिता इडा च पिङ्गला चैव सुषुम्ना प्राणरूपिणी। गान्धारी पञ्चमी पञ्चा ननादिपरिपूजिता तथ्यविद्या तथ्यरूपा तथ्यमार्गानुसारिणी। तत्त्वप्रिया तत्त्वरूपा तत्त्वज्ञानात्मिका नघा ताण्डवाचारसन्तुष्टा ताण्डवप्रियकारिणी। तालदानरता क्रूरा तापिनी तरणी प्रभा त्रपायुक्ता त्रपामुक्ता तर्पिता तृप्तिकारिणी। तारुण्यभावसन्तुष्टा शक्तिर्भक्तानुरागिणी। शिवासक्ता शिवरतिः शिवभक्तिपरायणा ताम्रद्युतिस्ताम्ररागा ताम्रपात्रप्रभोजिनी। बलभद्रप्रेमरता बलिभुग्बलिकल्पिनी रामरूपा रामशक्ति रामरूपानुकारिणी। इत्येतत्कथितं देवी रहस्यं परमाद्भुतं श्रुत्वा मोक्षमवाप्नोति तारादेव्याः प्रसादतः। य इदं पठति स्तोत्रं तारास्तुतिरहस्यकं सर्वसिद्धियुतो भूत्वा विहरिष्यति मण्डले। तस्यैव मन्त्रसिद्धिः स्यान् मम सिद्धिरनुत्तमा भवत्येव महामाये सत्यं सत्यं न संशयः। मन्दे मङ्गलवारे च यः पठेन्निशि संयतः तस्यैव मन्त्रसिद्धिः स्यात् गाणपत्यं लभेत् सः। श्रद्धया श्रद्धया वापि पठेत् तारारहस्यकं सोचिरेणैव कालेन जीवन्मुक्तः शिवो भवेत्। सहस्रावर्तनात् देवे पुरश्चर्या फलं लभेत्। एवं सततयुक्ता ये ध्यायन्तस्त्वामुपासते ते कृतार्था महेशानि मृत्युसंसारवर्त्मनः। श्रीशिव उवाच। ॐ तारिणी तरला तन्वे तारा तरुणवल्लरी तीव्ररूपा तरी श्यामा तनुषेण पयोधरा तुरीया तरुणा तीव्रा गमना नीलवाहिनी उग्रतारा जया चण्डी श्रीमदेकजटाशिरा तरुणी शाम्भवी छिन्ना भाला च भद्रतारिणी उग्रा चोग्रप्रभा नीला कृष्णा नीलसरस्वती द्वितीया शोभना नित्या नवीना नित्यनूतना चण्डिका विजयाराध्या देवी गगनवाहिनी अट्टहास्या करालास्या चरास्यादितिपूजिता सगुणा सगुणाराध्या हरीन्द्रदेवपूजिता रक्तप्रिया च रक्ताक्षी। रुधिरास्य विभूषिता। बलिप्रिया बलिरता दुर्गा बलवती बला बलप्रिया बलरता बलराम प्रपूजिता। अर्धकेशेश्वरी केशा केशवासविभूषिता पद्ममाला च पद्माक्षी कामाख्या गिरिनन्दिनी। दक्षिणा चैव दक्षा च दक्षजा दक्षिणे रता वज्रपुष्पप्रिया रक्ता प्रिया कुसुमभूषिता। माहेश्वरी महादेव प्रिया पञ्चविभूषिता इडा च पिङ्गला चैव सुषुम्ना प्राणरूपिणी। गान्धारी पञ्चमी पञ्चा ननादिपरिपूजिता तथ्यविद्या तथ्यरूपा तथ्यमार्गानुसारिणी। तत्त्वप्रिया तत्त्वरूपा तत्त्वज्ञानात्मिका नघा ताण्डवाचारसन्तुष्टा ताण्डवप्रियकारिणी। तालदानरता क्रूरा तापिनी तरणी प्रभा त्रपायुक्ता त्रपामुक्ता तर्पिता तृप्तिकारिणी। तारुण्यभावसन्तुष्टा शक्तिर्भक्तानुरागिणी। शिवासक्ता शिवरतिः शिवभक्तिपरायणा ताम्रद्युतिस्ताम्ररागा ताम्रपात्रप्रभोजिनी। बलभद्रप्रेमरता बलिभुग्बलिकल्पिनी रामरूपा रामशक्ति रामरूपानुकारिणी। इत्येतत्कथितं देवी रहस्यं परमाद्भुतं श्रुत्वा मोक्षमवाप्नोति तारादेव्याः प्रसादतः। य इदं पठति स्तोत्रं तारास्तुतिरहस्यकं सर्वसिद्धियुतो भूत्वा विहरिष्यति मण्डले। तस्यैव मन्त्रसिद्धिः स्यान् मम सिद्धिरनुत्तमा भवत्येव महामाये सत्यं सत्यं न संशयः। मन्दे मङ्गलवारे च यः पठेन्निशि संयतः तस्यैव मन्त्रसिद्धिः स्यात् गाणपत्यं लभेत् सः। श्रद्धया श्रद्धया वापि पठेत्तारारहस्यकं सोचिरेणैव कालेन जीवन्मुक्तः शिवो भवेत्। सहस्रावर्तनाद्देवे पुरश्चर्या फलं लभेत्। एवं सततयुक्ता ये ध्यायन्तस्त्वामुपासते ते कृतार्था महेशानि मृत्युसंसारवर्त्मनः। श्रीस्वर्णमालातन्त्रे ताराशतनाम स्तोत्रम्। अथ श्रीब्रह्मचारिणी स्तोत्रम्। ध्यानं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरा ब्रह्मचारिणी शुभाम्। ॐ श्री ब्रह्मचारिण्यै नमः। ध्यानं समर्पयामि। तपश्चारिणी त्वं हि तापत्रयनिवारणीं ब्रह्मरूपधरा ब्रह्मचारिणी प्रणमाम्यहं। शङ्करप्रिया त्वं हि भुक्तिमुक्तिदायिनी शान्तिदा ज्ञानदा ब्रह्मचारिणी प्रणमाम्यहं। श्री ब्रह्मचारिणी स्तोत्रम्। ॐ श्री गणेशाय नमः। अथ श्री कुलदेवी स्तोत्रम्। ध्यानं कुलदेवी महाभागे कुलाद्रिकृतकेतने प्रसन्ना भव मह्यं त्वं कुलदेवी नमोऽस्तु ते। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां। त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी, भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियङ्करे बालानां हितकारिणी, कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रे मण्डलसम्भूता राज्यवैभवकारिणी, प्रकटितां सुरेशानी वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः, त्वद्वत्सलोऽहं माद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे, सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत्, तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरे। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा, अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी, कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी, वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत्, विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी, भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियङ्करे बालानां हितकारिणी, कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रे मण्डलसम्भूता राज्यवैभवकारिणी, प्रकटितां सुरेशानी वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः, त्वद्वत्सलोऽहं माद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे, सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत्, तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरे। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा, अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी, कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी, वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत्, विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी, भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियङ्करे बालानां हितकारिणी, कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रे मण्डलसम्भूता राज्यवैभवकारिणी, प्रकटितां सुरेशानी वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः, त्वद्वत्सलोऽहं माद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे, सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरे। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियङ्करे बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रे मण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः त्वद्वत्सलोऽहं माद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरे। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियङ्करे बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रे मण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः त्वद्वत्सलोऽहं माद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरे। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत्। विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी, भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियङ्करे बालानां हितकारिणी, कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रे मण्डलसम्भूता राज्यवैभवकारिणी, प्रकटितां सुरेशानी वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः, त्वद्वत्सलोऽहं माद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे, सर्वदास्माकं कुले भूयात् मङ्गलानुशासनम्। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत्, तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरे। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा, अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी, कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी, वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत्, विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी, भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियङ्करे बालानां हितकारिणी, कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रे मण्डलसम्भूता राज्यवैभवकारिणी, प्रकटितां सुरेशानी वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः, त्वद्वत्सलोऽहं माद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे, सर्वदास्माकं कुले भूयात् मङ्गलानुशासनम्। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत्, तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरे। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा, अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी, कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी, वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत्, विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी, भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियङ्करे बालानां हितकारिणी, कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रे मण्डलसम्भूता राज्यवैभवकारिणी, प्रकटितां सुरेशानी वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः, त्वद्वत्सलोऽहं माद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरे। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियङ्करे बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रे मण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः त्वद्वत्सलोऽहं माद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरे। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियङ्करे बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रे मण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः त्वद्वत्सलोऽहं माद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरे। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता। त्वया हि सम्पूर्णजगत्। विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी। भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियङ्करे बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रे मण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वद्वत्सलोऽहं माद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृते पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरे। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। श्रीकुलदेवी स्तोत्रम्।